नमो भवाय च रुद्राय च नमः सर्पाय च वसुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपटिने च पुट्टकेशाय च नमः सहस्राक्षाय च भगवने च नमो गिरिशयाय च श्रीविष्टाय च नमो मृडुष्टामाय च कुमते च नमो स्वाय च वामनाय च बृहते च बर्हीयसे च नमो वृद्धाय च समृद्धये च नमो ज्ञाय च प्रथमाय च नमः आसवेचाधिराय च नमः सिद्ध्याय च सिद्ध्याय च नमः उर्व्याय च औष्मन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलाय च नमो जघन्याय च पुण्याय च नमः सोव्याय च जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो प्रजाय च खल्याय च नमो बण्याय च कृशाय च नमः श्रवाय च पदश्रवाय च नमः सुप्रेणाय च सुरहाय च नमः सूराय च वेदिने च नमो वेलमिणे च कवचिने च नमो बर्मिणे च बरोधिने च नमः सुदाय च सुरसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो दिशवे च प्रसाय च नमो निखङ्गणे च उग्रमते च नमो श्रीक्षेकायुधिने च नमः स्वायुधाय च धर्मणे च नमः सूर्याय च पद्याय च नमः कार्याय च कवराय च नमः गुल्याय च सस्याय च नमो